ಎಲ್ಲರಿಗೂ ನಮಸ್ಕಾರ ನಾನು ಈಗಾಗಲೇ ಸೌಂದರ್ಯ ಲಹರಿಯನ್ನು ಹತ್ತು ಹತ್ತು ಶ್ಲೋಕಗಳನ್ನು ಒಂದೊಂದು ಭಾಗಗಳಾಗಿ ವಿಂಗಡಿಸಿ ಆ ಒಂದೊಂದು ಭಾಗಗಳು ಕೂಡ ಒಂದೊಂದು ರಾಗದಲ್ಲಿ ಇರುತ್ತೆ ಹಾಗೆ ಅದನ್ನು ವಿಡಿಯೋ ಮಾಡಿ ಅಪ್ಲೋಡ್ ಮಾಡಿದ್ದೇನೆ ಆದರೆ ಈಗ ವಿಡಿಯೋಗಳು ಮಾಡ್ತಾ ಇರೋದು ಹತ್ತು ಹತ್ತು ಶ್ಲೋಕಗಳನ್ನು ಹತ್ತು ಭಾಗಗಳನ್ನಾಗಿ ವಿಂಗಡಿಸಿ ಪೂರ್ತಿ ಎಲ್ಲ ಒಂದೇ ರಾಗದಲ್ಲಿರುತ್ತೆ ಒಂದೊಂದು ವಿಡಿಯೋ ಹತ್ತು ಶ್ಲೋಕಗಳನ್ನು ಒಳಗೊಂಡಿರುತ್ತೆ ಆಸಕ್ತ ಇರುವವರು ಇದ್ರ ಜೊತೆ ಹಾಡಿ ಹಾಡಿ ಕಲ್ತ್ಕೊಳ್ಬಹುದು ಇದು ಎರಡನೇ ಭಾಗ ಅಂದರೆ ಹನ್ನೊಂದರಿಂದ ಇಪ್ಪತ್ತನೇ ಶ್ಲೋಕದವರೆಗೂ ಚತುರ್ಭೀ ಶ್ರೀಕಂಠೈ ಶಿವಯುವತಿ ಭೀ ಪಂಚಭೀರಭಿ ಪ್ರಭಿನ್ನಾಭೀ ಶಂಭೋರ್ नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशद् वसुदलकलाश्रत्रिवलया त्रिरेखाभिः सार्धं तव शरणकोणाः परिणतः त्वदीयं सौन्दर्यं तु हि न गिरिकन्ये कवीन्द्रा कल्पन्ते कथमपि विरिञ्चिप्रभृतयः यदा लोकौत्सुक्या अमरललना यान्ति मनसा तपोभिर्दुष्प्राम् अपि गिरिशसायोज्यपदवीम् नरं वर्षीयांसम् नयनविरसं नन्मसुजडं तवा पाङ्गालोके पतितमनुधावन्ति शतशः गलद्वेणीबन्धाः कुचकलशविस्रस्तसि चयाः अठा त्रुट्यत्काञ्च्यो विगलितदुकूलायुवतयः क्षितौ षट्पञ्चाशद् द्विसमधिकपञ्चाशदुदके हुताशे द्वाषष्टिश्चतुरधिकपञ्चाशदनिले दिवे द्विषणृष्मन्मनसि चतुःषष्टिरिति ये मयूखास्ते शाम अप्युपरि तव पादाम्बुजयुगम् शरज्योत्स्नाशुद्धां शशियुतजटाजूटमकुटां वरत्रासात्राणा स्फटिकघुटिका पुस्तककरां सकृत्वा नत्वा, नत्वा कथमिव सतां सन्निदधते मधुक्षीरद्राक्ष मधुरिमधुरिणाः फणितयः कवीन्द्राणां चेतः कमलवनबालातपरुचिं भजन्ते ये सन्तः कतिचिदरुणामेव भवतीं विरञ्चिप्रेयस्ताः तरुणतरशृङ्गारलहरी गभीराभिर्वाग्भिर्विदधति सतां रञ्जनममी सवित्रिर्वाचा शशिमणिशिलाभंगचिवशिनियाद्भिस्ता सहजननी सचिंत यहाँ महता भंगरुचिचोवाग्देवी वदन कमला मोद मधुर तनुच्छायाभिस्ते तरुणतरणि श्रीसरणिभिर्दिवं सर्वा मूर्वी अरुणि मनिमग्नां स्मरति यः भवन्त्यस्य त्रस्य सहोर्वश्यावश्याः कति कति न गीर्वाणगणिकाः मुखं बिन्दुं कृत्वा कुचयुगमधस्तस्य तदधो हरार्धं ध्यायेद्यो हरमहिषिते मन्मथकलां ससद्यः संक्षोभं। नयति वनिता इत्यतिलघू त्रिलोकीमप्याशु भ्रमयति रविन्दुस्तनयुगाम् किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसं हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिवयः ससर्पाणां दर्पम् ಶಮಯತಿ ಜ್ವರ ಜ್ವರಪ್ಲಷ್ಟಾ ಸುಖಯತಿ ಸುಧಾಧಾರ ಸಿರಯ ಧನ್ಯವಾದಗಳು ಇದರ ಜೊತೆ ಹಾಡಿ ಹಾಡಿ ಕೇಳಿ ಕೇಳಿ ಕಲಿಯಬಹುದು ಸುಲಭವಾಗಿ